नमः मित्रेभ्यः। सम्प्रति अहमस्मि सम्बलपुर क्षेत्रे, सम्बलपुर मण्डले, सम्बलपुर जिलायां। पश्यन्तु, वेल्कम् टु सम्बलपुर अस्ति, नाम सम्बलपुरं प्रति सुस्वागतम्। इतः गमिष्यामि बरगड क्षेत्रं, एवं ततः गमिष्यामि सोनपुर क्षेत्रं। तत्र मम एकं मित्रमस्ति, नाम तस्य नाम सुश्रुत कुमार पुरोहित। स मम घनिष्ठमित्रं, स रूपेश इव। एवं सम्बलपुर क्षेत्रे मम प्रथमवार आगमनं। तर्हि भवन्तः सर्वे आगच्छन्तु। अत्र सम्बलपुर क्षेत्रे भगवती समलेश्वरी दिव्याः मन्दिरमस्ति। तर्हि ओडिसायाः पश्चिमक्षेत्रं, नाम पश्चिम ओडिसायाः प्रमुखस्थानोऽयं सम्बलपुरक्षेत्रं। तर्हि अहमस्मि, भवन्तः सर्वे आगच्छन्तु। पश्चिम ओडिसायाः यत् सौन्दर्यम् अस्ति तत् अनुभवं कृत्वा गच्छन्तु। एवं अत्र जनाः सम्बलपुरी भाषायां वार्तालापं कुर्वन्ति। एवं अत्र नृत्य, खाद्यपेय, वस्त्र सर्वं भिन्नमस्ति एवं बहु सुन्दरमस्ति। तर्हि भवन्तः सर्वे सम्बलपुर नाम पश्चिम ओडिसायाः क्षेत्रम् आगच्छन्तु। एवं पश्चिम ओडिसायां यानि क्षेत्राणि सन्ति तानि भ्रमणं कृत्वा गच्छन्तु। अस्तु, पुनर्मिलामः। जय जगन्नाथ, जय श्रीराम, जय मां समलेश्वरी।